शिवार्पणम् कासे क्षेत्रनिवासम् च कालभैरवदर्शनम् प्रयागे माधवम् दृष्ट्वा अघोरपापसंहारम् एकबिल्वम् शिवार्पणम् ओम् भवाय देवाय नमः ओम् सर्वाय देवाय नमः ओम् ईशानाय देवाय नमः ओम् पशुपतेर्देवाय नमः ओम् रुद्राय देवाय नमः ओम् मुद्राय देवाय नमः ओम् भीमाय देवाय नमः ओम् महते देवाय नमः ओम् भवस्य देवस्य नमः ओम् सर्वस्य देवस्य नमः ओम् ईशानस्य देवस्य नमः ओम् पशुपतेर्देवस्य नमः ओम् रुद्रस्य देवस्य नमः ओम् उग्रस्य देवस्य नमः ओम् भीमस्य देवस्य नमः ओम् महतो देवस्य नमो नमः ओम् शिवाय नमः ओम् महेश्वराय नमः ओम् शम्भवे नमः ओम् पिनाकिने नमः ओम् शशिशेखराय नमः ओम् वामदेवाय नमः ओम् विरूपाक्षाय नमः ओम् कपर्दिने नमः ओम् नीललोहिताय नमः ओम् शङ्कराय नमः ओम् शोडपाणये नमः ओम् खट्वाङ्गिने नमः ओम् विष्णुवल्लभाय नमः ओम् सुविविष्टाय नमः ओम् अम्बिकानाथाय नमः ओम् श्रीकण्ठाय नमः ओम् भक्तवत्सलाय नमः ओम् भवाय नमः ओम् सर्वाय नमः ओम् त्रिलोकेशाय नमः ओम् श्रीकण्ठाय नमः ओम् शिवाप्रियाय नमः ओम् उग्राय नमः ओम् कपालिने नमः ओम् कामारये नमः ओम् अन्धकासुरसूदनाय नमः ओम् गङ्गाधराय नमः ओम् ललाटाक्षाय नमः ओम् कालकालाय नमः ओम् कृपानधे नमः ओम् भीमाय नमः ओम् परशुहस्ताय नमः ओम् मृगपाणये नमः ओम् जटाधराय नमः ओम् कैलासवासने नमः ओम् कवचिने नमः ओम् कठोराय नमः ओम् त्रिपुरान्तकाय नमः ओम् वृषाङ्काय नमः ओम् वृषभारूढाय नमः ओम् भस्मोद्धूलित विग्रहाय नमः ओम् सामप्रियाय नमः ओम् स्वरमयाय नमः ओम् त्रयीमूर्तये नमः ओम् अनीश्वराय नमः ओम् सर्वज्ञाय नमः ओम् परमात्मने नमः ओम् सोमसूर्याग्निलोचनाय नमः ओम् हविषे नमः ओम् यज्ञमयाय नमः ओम् सोमाय नमः ओम् पञ्चवक्त्राय नमः ओम् महातपसे नमः ओम् लङ्किने भञ्जनाय नमः ओम् पञ्चवक्त्राय नमः ओम् सदाशिवाय नमः ओम् विश्वेश्वराय नमः ओम् वीरभद्राय नमः ओम् गणनाथाय नमः ओम् प्रजापतये नमः ओम् हिरण्यरेतसे नमः ओम् दुर्धर्षाय नमः ओम् गिरीशाय नमः ओम् गिरिशाय नमः ओम् अनघाय नमः ओम् भुजङ्गभूषणाय नमः ओम् भर्गाय नमः ओम् गिरिधन्वने नमः ओम् गिरिप्रियाय नमः ओम् कृत्तिवासते नमः ओम् पुरारातये नमः ओम् भगवते नमः ओम् प्रमदाधिपाय नमः ओम् मृत्युञ्जयाय नमः ओम् सूक्ष्मतनवे नमः ओम् जगद्व्यापने नमः ओम् जगद्गुरवे नमः ओम् व्योमकेशाय नमः ओम् महासेनजनकाय नमः ओम् चारुविक्रमाय नमः ओम् रुद्राय नमः ओम् भूतपतये नमः ओम् स्थानवे नमः ओम् महिर्बुद्धियाय नमः ओम् दिगम्बराय नमः ओम् अष्टमूर्तये नमः ओम् अनेकात्मने नमः ओम् सात्विकाय नमः ओम् शुद्धविग्रहाय नमः ओम् शाश्वताय नमः ओम् खण्डपर्धवे नमः ओम् अजाय नमः ओम् पाशविमोचकाय नमः ओम् मृडाय नमः ओम् पशुपतये नमः ओम् देवाय नमः ओम् महादेवाय नमः ओम् अव्ययाय नमः ओम् हरये नमः ओम् पूषदन्तविधे नमः ओम् अव्यक्ताय नमः ओम् दक्षाध्वरहराय नमः ओम् हराय नमः ओम् भगनेत्रभिधे नमः ओम् अव्यक्ताय नमः ओम् सहस्राक्षाय नमः ओम् सहस्रपदे नमः ओम् अपवर्गप्रदाय नमः ओम् अनन्ताय नमः ओम् तारकाय नमः ओम् परमेश्वराय नमः ओम् श्रीपार्वती रामलिङ्गेश्वरस्वामिने नमो नमः नानाविध परिमलपत्र पुष्पाणि समर्पयामि ओम् धूर्वज धूर्वधूर्वन्तम् धूर्वतम् योत्नान् धूर्वजतम् धूर्